श्रीरामचन्द्राष्टकम्। सुग्रीवमित्रं परमं पवित्रं सीताकळत्रं नवमेघगात्रं कारुण्यपात्रं शतपत्रनेत्रं श्रीरामचन्द्रं सततं नमामि। संसारसारं निगमप्रचारं धर्मावतारं हृतभूमिभारं सदा विकारं सुखसिन्धुसारं श्रीरामचन्द्रं सततं नमामि। लक्ष्मीविलासं जगतां निवासं लङ्काविनाशं भुवनप्रकाशं भूदेववासं शरदिन्दुहासं श्रीरामचन्द्रं सततं नमामि। मन्दारमालं वचने रसालं गुणैर्विशालं हतसप्ततालं क्रव्यादकालं सुरलोकपालं श्रीरामचन्द्रं सततं नमामि। वेदान्तगानं सकलैत्समानं हृतारिमानं दृशतप्रदानं गजेन्द्रयानं विगतावसानं श्रीरामचन्द्रं सततं नमामि। श्यामाभिरामं नयनाभिरामं गुणाभिरामं वचनाभिरामं विश्वप्रणामं कृतभक्तकामं श्रीरामचन्द्रं सततं नमामि। लीलाशरीरं रणरङ्गधीरं विश्वैकसारं रघुवंशहारं गम्भीरवादं जितसर्ववादं श्रीरामचन्द्रं सततं नमामि। खले कृतान्तं स्वजने विनीतं सामोपगीतं मनसा प्रतीतं रागेण गीतं वचनादतीतं श्रीरामचन्द्रं सततं नमामि। श्रीरामचन्द्रस्य वराष्टकं त्वं मयेरितं देवि मनोहरं ये पठन्ति शृण्वन्ति गृह्णन्ति भक्त्या ते स्वीयकामान् प्रलभन्ति नित्यम्। इति श्रीरामचन्द्राष्टकम्। इति शतकोटिरामचरितान्तर्गते श्रीमदानन्दरामायणे वाल्मीकिये सारखण्डे युद्धचरिते द्वादशसर्गान्तर्गतं श्रीरामाष्टकं समाप्तम्।